Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. The link for the previous parts is given in the description box. Today we will be chanting Kunti Stuti. Kunti's spontaneous glorification of Lord Krishna and her description of the spiritual path are immortalized in Mahabharata and the Bhagavad Puran, that is Srimad Bhagavatam, and they have been recited, chanted and sung by sages and philosophers for thousands of years. Bhavesmin klishya mananam avidya kama karmabhihi shravana smaranarhani karishyanniti kechana. Bhavesmin klishya mananam avidya kama karmabhihi shravana smaranarhani karishyanniti kechana. Bhavesmin klishyamananam avidyakamakakarmabhihi shravanasmaranarhani karishyanniti kechana. Shunvanti gayanti grunantya bhikshnasah smaranti nandanti tavehitam janaha ta eva pashyantya chirena tavakam bhava pravaho paramam padambujam. Shunvanti gayanti grunantya bhikshnasah smaranti nandanti tavehitam janaha ta eva pashyantya chirena tavakam bhava pravaho paramam padambujam. Shunvanti gayanti grunantya bhikshnasah smaranti nandanti tavehitam janaha ta eva pashyantya chirena tavakam bhava pravaho paramam padambujam. Apyadya nastvam swakrute hita prabho jihasasi svit surudonu जीविनः येषां न चान्यत् भवतः पदाम्बुजात् पारायणं राजसु योजितां हसाम्. अप्यद्य नस्त्वं स्वकृते हित प्रभो जिहाससि स्वित् सुहृदोनु जीविनः येषां न चान्यत् भवतः पदाम्बुजात् पारायणं राजसु योजितां हसाम्. अप्यद्यनस्त्वं स्वकृते हितप्रभो जिहाससि स्वित्सुहृदोनुजीविनः येषां न चान्यद्भवतः पदाम्बुजात् पारायणं राजसु योजितां हसाम्. के वयं नाम रूपाभ्यां यदुभिः सह पाण्डवाः भवतो दर्शनं यर्हि ऋषिकानाम् इवेशुतुः. के वयं नाम रूपाभ्यां यदुभिः सह पाण्डवाः भवतो दर्शनं यर्हि
ऋषिकानाम् इवेशितुः केवयं नामरूपाभ्यां यदुभिः सह पाण्डवाः भवतो दर्शनं यर्हि ऋषिकानाम् इवेशितुः नेयं शोभिष्यते तत्र यतेदानीं गदाधर त्वत्पदैरङ्किता भाति स्वलक्षणविलक्षितैः नेयं शोभिष्यते तत्र यतेदानीं गदाधर त्वत्पदैरङ्किता भाति स्वलक्षणविलक्षितैः नेयं शोभिष्यते तत्र यतेदानीं गदाधर त्वत्पदैरङ्किता भाति स्वलक्षणविलक्षितैः इमे जनपदाः सुहृद्धाः सुपक्वौषधि वीरुदः वनाद्रि नद्युदन्वन्तो हे दन्ते तव वीक्षितैः इमे जनपदाः सुहृद्धाः सुपक्वौषधि वीरुदः वनाद्रि नद्युदन्वन्तो हे दन्ते तव वीक्षितैः इमे जनपदा सुहृद्धाः सुपक्वौषधिवीरुदः वनाद्रिनद्युदन्वन्तो हे दन्ते तव वीक्षितैः अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेह पाशम् इमं चिन्धि दुडं पाण्डुषु वृष्णिषु अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेह पाशम् इमं चिन्धि दुडं पाण्डुषु वृष्णिषु अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेहपाशम् इमं चिन्धि दुडं पाण्डुषु वृष्णिषु त्वयि मे नन्य विषया मतिर्मधुपते सकृत् रतिं यद्वहतात् अद्धा गङ्गे औग मुदन्वती त्वयि मे नन्य विषया मतिर्मधुपते सकृत् रतिं यद्वहतात् अद्धा गङ्गे औग मुदन्वती त्वयि मे नन्यविषया मतिर्मधुपते सकृत् रतिम् उद्वहतादद्धा गङ्गे औगमुदन्वती श्रीकृष्ण कृष्णसख रुष्णयुष भाव निद्र ग्राजन्य वंश दहनान पवर्ग वीर्य गोविंद गोद्विज सुरार्ति हरावतार योगेश्वरा खिल गुरो भगवन् नमस्ते श्रीकृष्ण कृष्णसख रुष्णयुष भाव निद्र ग्राजन्य वंश दहनान पवर्ग वीर्य
गोविन्द गोद्विज सुरार्ति हरावतार योगेश्वराखिल गुरो भगवन् नमस्ते। श्रीकृष्ण कृष्ण सकरुष्ण युषभावनेद्र ग्राजन्यवंसदहनानपवर्गवीर्य गोविन्द गोद्विजसुरार्ति हरावतार योगेश्वराखिल गुरो भगवन्नमस्ते इति कुन्तीकृता श्रीकृष्ण स्तुति समाप्ता। यदक्षर पदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोस्तुते। विसर्ग बिंदु मात्राणि पद पादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्य भावेन रक्ष रक्ष नारायण। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोस्तुते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष नारायण। Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.